प्रथमचरणे भूर्लोके जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तान्तर्गत नेपालदेशे पाशुपतक्षेत्रे पशुपतेः गुह्यकाले पूर्वदिग्भागे हिमाचलस्य दक्षिणदिग्भागे अरुण वरुण तमरमध्ये तमरनिकटे धनकुटामण्डलान्तर्गत मूलघट्टनाम्नि ग्रामस्थाने तमरिगङ्गाया तटे विश्रामेश्वर शिवपाञ्चायन शरण्ये विश्रान्तिधामतीर्थे इह पुण्यभूमौ षष्टिसहस्राणां मध्ये सिद्धार्थिनाम्नि संवत्सरे श्री सूर्ये उत्तरायणे शिशिर ऋतौ सौरेण फाल्गुनमासे चान्द्रेण फाल्गुन कृष्णपक्षान्तर्गत त्रयोदशी अन्तर्गत चतुर्दशी पनि होला हैन। चतुर्दश्यां शुभपुण्यतिथौ रवि वासरान्तायाम् अद्येह कुम्भराशिस्थिते श्री सूर्ये चन्द्रमा मकर यथा राशिस्थिते चन्द्रमसि मिथुन राशिस्थिते देवगुरौ अन्येषु शेषेषु ग्रहेषु यथा यथा स्थानस्थितेषु सत्सु एवं ग्रहगण विशेषण विशिष्टान्वितायां सुपुण्यतिथौ अद्येह शाण्डिल्य गोत्रस्य शाण्डिल्य अस्त देवल प्रवरान्वितस्य माध्यमिक सूर्यदेवी पद्मप्रसाद शर्मा मम पत्नी गीता टोलकुमारी नाम्नी सहितस्य च अस्माकं भागिनेय राधना सहितस्य च पूर्वकल्पित भावना पूर्वकल्पित भावनानुसारेण अस्माकं श्री सदाशिव प्रीतिद्वारा समस्त पाप क्षयपूर्वक नाना नाना सुख भोग उत्तरम अक्षय मोक्ष पद प्राप्त्यर्थं शिवरात्रि व्रतांगत्वेन प्रथम प्रहरस्य साम्ब सदाशिव पूजन अर्चनादि कर्म तथा लक्ष्यवर्तिका द्वारा महाआरतिकं कर्म च वयं करिष्यामहे।